आर्याशतकं श्लोकम्स् 1 to 10 कारणपरचिद्रूपा काञ्चीपुरसीम्निकामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीनिलयं करधृतकोदण्डबाणश्रीनिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चीनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वं पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारं परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं च कास्ति निगमानां श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयाम् आद्यामारूढयौवनाटोपाम् आगमवतंसकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चीगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तम्।